मे कामः समृद्ध्यताम् श्रियो मे कामः समृद्ध्यताम्। बोलो गणेश महाराज की कल्याण मूर्ति महागणपति स्वामी की सिद्धि बुद्धि सहित श्री महागणपति स्वामी की। प्रजा में कामः समृद्ध्यताम् पशवो में कामः समृद्ध्यताम् यज्ञो में कामः समृद्ध्यताम् श्रियो में कामः समृद्ध्यताम्। प्रजापतिस्त्रियाम्युषः मुष्टयोरथदाप्सवम् कामस्य तृप्यमानन्दम् तस्य आग्ने भाजयेह मा आमोद प्रमोद आनन्दः मुष्टयोर्निहितः सपः श्रुत्वेव कामस्य तृप्याणि दक्षिणानां प्रतिग्रहे मनसश्चित्तमाकूतिम् वाचः सत्यमसीमहि वसूनागं रूपमन्नस्य यशस्त्री सृजतामयि यदाहमस्य अतृपग्गुस्त्रिजै पवानो यदा स्त्री तृप्यते बगुंसि प्रिये प्रिया एवं भगस्य तृप्याणि यज्ञस्य काम्यप्रियः दधामि त्यग्निर्वदति तदेत वायुः तदु अन्तेत सत्यं चन्द्रमाः आदित्यः सत्यमुमिति आपत्सः सत्यमाभरन्तु यशो यज्ञस्य दक्षिणां प्रजा मे कामः समृद्ध्यताम् यज्ञो मे कामः समृद्ध्यताम् श्रियो मे कामः समृद्ध्यताम्। वट्रवेल मुरुगन के कल्याण मुरुगन के वल्ली देवसेना समेत श्री सुब्रह्मण्येश्वर स्वामी की। प्रजा में कामः समृद्ध्यताम् पशवो में कामः समृद्ध्यताम् यज्ञो में कामः समृद्ध्यताम् श्रियो में कामः समृद्ध्यताम् यज्ञो में कामः समृद्ध्यताम्।